96th shloka words. धैर्याङ्कुशेन धैर्याङ्कुशेन निभृतं। निभृतं। धैर्याङ्कुशेन निभृतं। धैर्याङ्कुशेन निभृतं। रभसादाकृष्य रभसादाकृष्य भक्तिशृङ्खलया। भक्तिशृङ्खलया। Full line. रभसादाकृष्य भक्तिशृङ्खलया। रभसादाकृष्य भक्तिशृङ्खलया। पुरहर पुरहर चरणालाने। चरणालाने। पुरहर चरणालाने। पुरहर चरणालाने। हृदयमदेभं हृदयमदेभं बधान बधान चिद्यन्त्रैः। चिद्यन्त्रैः। Full line. हृदयमदेभं बधान चिद्यन्त्रैः। हृदयमदेभं बधान चिद्यन्त्रैः। With tune. धैर्याङ्कुशेन निभृतं। धैर्याङ्कुशेन निभृतं। रभसादाकृष्य भक्तिशृङ्खलया। रभसादाकृष्य भक्तिशृङ्खलया। पुरहर चरणालाने। पुरहर चरणालाने। हृदयमदेभं बधान चिद्यन्त्रैः। हृदयमदेभं बधान चिद्यन्त्रैः। Full shloka. धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया। पुरहर चरणालाने हृदयमदेभं बधान चिद्यन्त्रैः। 97th shloka words. प्रचरत्यभितः प्रचरत्यभितः प्रगल्भ प्रगल्भ वृत्त्या। वृत्त्या। प्रगल्भवृत्त्या। प्रगल्भवृत्त्या। Full line. प्रचरत्यभितः प्रगल्भवृत्त्या। प्रचरत्यभितः प्रगल्भवृत्त्या। मदवानेष मदवानेष मनःकरी मनःकरी गरीयान्। गरीयान्। Full line. मदवानेष मनःकरी गरीयान्। मदवानेष मनःकरी गरीयान्। परिगृह्य परिगृह्य नयेन नयेन भक्तिरज्ज्वा। भक्तिरज्ज्वा। Full line. परिगृह्य नयेन भक्तिरज्ज्वा। परिगृह्य नयेन भक्तिरज्ज्वा। परम परम स्थाणुपदं स्थाणुपदं दृढं दृढं नयामुं। नयामुं। Full line. परमस्थाणुपदं कम दृढं नयामुं। परमस्थाणुपदं दृढं नयामुं। With tune. प्रचरत्यभितः प्रगल्भवृत्त्या। प्रचरत्यभितः प्रगल्भवृत्त्या। मदवानेष मनः करीगरीयान्। मदवानेष मनः करीगरीयान्। परिगृह्य नयेन भक्तिरज्ज्वा। परिगृह्य नयेन भक्तिरज्ज्वा। परमस्थाणुपदं परमस्थाणुपदं दृढं नयामुं। दृढं नयामुं। Full shloka. प्रचरत्यभितः प्रगल्भवृत्त्या। मदवानेष मनः करीगरीयान्। परिगृह्य नयेन भक्तिरज्ज्वा। परमस्थाणुपदं दृढं नयामुम्। 98th shloka words. सर्वालङ्कारयुक्तां सर्वालङ्कारयुक्तां सरलपदयुतां सरलपदयुतां साधुवृत्तां साधुवृत्तां सुवर्णां। सुवर्णां। Full line. सर्वालङ्कारयुक्तां कम। सरलपदयुतां कम साधुवृत्तां सुवर्णाम्। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां। सद्भिः। सद्भिः। संस्तूयमानां। संस्तूयमानां। सद्भिः संस्तूयमानां। सद्भिः संस्तूयमानां। कम सरसगुणयुतां। सरसगुणयुतां। कम लक्षितां। लक्षितां। लक्षणाढ्यां। लक्षणाढ्यां। लक्षितां लक्षणाढ्यां। लक्षितां लक्षणाढ्याम्। उद्यद्भूषाविशेषाम्। उद्यद्भूषाविशेषाम्। उपगतविनयाम्। उपगतविनयाम्। द्योतमानार्थरेखाम्। द्योतमानार्थरेखाम्। फुल् लैन्। उद्यद्भूषाविशेषां कम उपगतविनयां कम द्योतमानार्थरेखाम्। उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम्। कल्याणीं। कल्याणीं। देव। देव। गौरीप्रिय। गौरीप्रिय। मम। मम। कविताकन्यकां। कविताकन्यकां। त्वं गृहाण। त्वं गृहाण। फुल् लैन्। कल्याणीं देव गौरीप्रिय मम कविताकन्यकां त्वं गृहाण। कल्याणीं देवगौरीप्रिय मम कविताकन्यकां त्वं गृहाण। No comma in the fourth line. With tune. सर्वालङ्कारयुक्तां। सर्वालङ्कारयुक्तां। सरलपदयुतां। सरलपदयुतां। साधुवृत्तां सुवर्णां। साधुवृत्तां सुवर्णां। सद्भिः संस्तूयमानां। सद्भिः संस्तूयमानां। सरसगुणयुतां। सरसगुणयुतां। लक्षितां लक्षणाढ्याम्। लक्षितां लक्षणाढ्याम्। उद्यद्भूषाविशेषाम्। उद्यद्भूषाविशेषाम्। उपगतविनयाम्। उपगतविनयाम्। द्योतमानार्थरेखाम्। द्योतमानार्थरेखाम्। कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण। कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण। फुल् श्लोक। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण। कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण। 99th shloka. Words. इदं ते। इदं ते। युक्तं वा। युक्तं वा। परमशिव। परमशिव। कारुण्यजलधे। कारुण्यजलधे। फुल् लैन्। इदं ते युक्तं वा कम परमशिव कारुण्यजलधे। इदं ते युक्तं वा परमशिवकारुण्यजलधे। गतौ। गतौ। तिर्यग्रूपं। तिर्यग्रूपं। तव। तव। पदशिरोदर्शनधिया। पदशिरोदर्शनधिया। फुल् लैन्। गतौ तिर्यग्रूपं कम तव पदशिरोदर्शनधिया। गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया। हरिब्रह्माणौ। हरिब्रह्माणौ। तौ। तौ। दिवि भुवि। दिवि भुवि। चरन्तौ। चरन्तौ। श्रमयुतौ। श्रमयुतौ। फुल् लैन्। हरिब्रह्माणौ तौ कम दिवि भुवि चरन्तौ श्रमयुतौ। हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ। कथं। कथं। शम्भो। शम्भो। स्वामिन्। स्वामिन्। कथय। कथय। मम। मम। वेद्योऽसि। वेद्योऽसि। पुरतः। पुरतः। फुल् लैन्। कथं शम्भो स्वामिन् कम कथय मम वेद्योऽसि पुरतः। कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः। वित् ट्यून्। इदं ते युक्तं वा। इदं ते युक्तं वा। परमशिवकारुण्यजलधे। परमशिवकारुण्यजलधे। गतौ तिर्यग्रूपं। गतौ तिर्यग्रूपं। तव पदशिरोदर्शनधिया। तव पदशिरोदर्शनधिया। हरिब्रह्माणौ तौ। हरिब्रह्माणौ तौ। दिवि भुवि चरन्तौ श्रमयुतौ। दिवि भुवि चरन्तौ श्रमयुतौ। कथं शम्भो स्वामिन्। कथं शम्भो स्वामिन्। कथय मम वेद्योऽसि पुरतः। कथय मम वेद्योऽसि पुरतः। फुल् श्लोक। इदं ते युक्तं वा परमशिवकारुण्यजलधे। गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया। हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ। कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः। श्लोक। स्तोत्रेणालं। स्तोत्रेणालम्। अहं। अहं। प्रवच्मि। प्रवच्मि। न। न। मृषा। मृषा। स्तोत्रेणालम् अहं प्रवच्मि न मृषा कम। स्तोत्रेणालम् अहं प्रवच्मि न मृषा। देवा। देवा। विरिञ्चादयः। विरिञ्चादयः। देवा विरिञ्चादयः। देवा विरिञ्चादयः। स्तुत्यानां। स्तुत्यानां। गणना। गणना। प्रसंग। प्रसंग। समये। समये। गणना प्रसंग समये। गणना प्रसंग समये। स्तुत्यानां गणना प्रसंग समये। स्तुत्यानां गणना प्रसंग समये। कम त्वां। त्वां। अग्रगण्यं। अग्रगण्यं। विदुः। विदुः। त्वाम् अग्रगण्यं विदुः। त्वाम् अग्रगण्यं विदुः। माहात्म्याग्र। माहात्म्याग्र। विचारण। विचारण। प्रकरणे। प्रकरणे। Will join. माहात्म्याग्र विचारण प्रकरणे। माहात्म्याग्र विचारण प्रकरणे। कम धानातुष। धानातुष। स्तोमवद्धूतास्त्वां। स्तोमवद्धूतास्त्वां। We will join. धानातुषस्तोमवद्धूतास्त्वां। धानातुषस्तोमवद्धूतास्त्वां। विदुरुत्तमोत्तमफलम्। विदुरुत्तमोत्तमफलम्। धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलम्। धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलम्। कम शम्भो। शम्भो। भवत्सेवकाः। भवत्सेवकाः। शम्भो भवत्सेवकाः। शम्भो भवत्सेवकाः। With tune. स्तोत्रेणालम् अहं प्रवच्मि न मृषा। स्तोत्रेणालम् अहं प्रवच्मि न मृषा। देवा विरिञ्चादयः। देवा विरिञ्चादयः। स्तुत्यानां गणनाप्रसङ्गसमये। स्तुत्यानां गणनाप्रसङ्गसमये। त्वाम् अग्रगण्यं विदुः। त्वाम् अग्रगण्यं विदुः। माहात्म्याग्रविचारणप्रकरणे। माहात्म्याग्रविचारणप्रकरणे। धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलम्। धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलम्। शम्भो भवत्सेवकाः। शम्भो भवत्सेवकाः। फुल् श्लोक। स्तोत्रेणालम् अहं प्रवच्मि न मृषा देवा विरिञ्चादयः। स्तुत्यानां गणनाप्रसङ्गसमये त्वाम् अग्रगण्यं विदुः। माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलम्। शम्भो भवत्सेवकाः। शम्भो भवत्सेवकाः। शम्भो भवत्सेवकाः।